भवति वास्तुशास्त्र अनुगुणं गृह निर्माणं करोमि इति सर्वे पृच्छन्ति। तो वास्तुशास्त्र विषये ये इदानीं बोधयन्तः भवन्ति, नक्शा नवीसाः भवन्ति, नक्शा निर्माणं कुर्वन्तः भवन्ति, ते के भवन्ति? नॉन संस्कृत जनाः भवन्ति। अहं गृहं क्रीतवान्, गृह क्रयण समये अहं पृष्टवान् वास्तु अनुगुणम् अस्ति वा भवतः गृहं? हाँ, तद्वदेव अस्ति। अस्तु, चलामः एकवारं। तत्र गत्वा अहं दृष्टवान् यत्र यत्र वास्तु दोषाः भवन्ति तदनुगुणमेव निर्माणं जातम् आसीत्। यत्र यत्र वास्तु दोषाः, पूर्व दिशायां शौचालयः, उत्तर पूर्व दिशायां ईशान कोण मध्ये शौचालयः, वास्तु दोषः अस्ति न वा? दक्षिणे दक्षिण दिशायां पाकशाला, वास्तु दोषः अस्ति न वा? किन्तु प्रचारं तेषां पोस्टर मध्ये उत्तमं बहु अधिकं लिखितम् आसीत्, वास्तु अनुगुणं गृहाणि अस्माकं, तथा प्रचारं कृतवन्तः। तो तादृशाः मूढाः जनाः अस्माकं व्यवस्थां नाशयन्तः सन्ति। तथैव यदि कोऽपि संस्कृतज्ञः वास्तुशास्त्र विषये अध्ययनं कृत्वा वदति चेत् उत्तमम्। इदानीं मम विश्वविद्यालये वास्तुशास्त्र विभागस्य आचार्याः सन्ति, एक विजिट निमित्तं 51,000 रूप्यकाणि स्वीकुर्वन्ति। जनाः प्रतीक्षां कुर्वन्ति मम गृहस्य विजिट कदा करोति एषः। तथा अवसराः सन्ति धनार्जनस्य, व्यवसायस्य संस्कृत क्षेत्रे, किन्तु अस्माकं ज्ञानमेव नास्ति, अस्माकं अनुसन्धानमेव नास्ति। एतदर्थं वयं अभिभावकानां पुरतः, छात्राणां पुरतः वक्तुमेव अक्षमाः भवामः। मित्राणि, तत् अनुसन्धानं, संस्कृत विषयकम् अनुसन्धानम् एतद् अस्माकमेव दायित्वम् अस्ति। यदि वयं सम्यक्तया अनुसन्धानं कृत्वा वदामः समाजस्य पुरतः चेत् समाजस्य धारणा परिवर्तिता भविष्यति, वातावरणं परिवर्तितं भविष्यति। इतोपि संस्कृतं पठित्वा किं करिष्यति इति। प्राचीन विषयाः ये सन्ति तेषां विषये, संस्काराणां विषये एतत्तु अस्ति एव, किन्तु प्रथमं वयं वक्तुं शक्नुमः। कोऽपि पिता वदति संस्कृतं पठित्वा किं करिष्यति, अस्माभिः वक्तव्यं संस्कृतं यदि भवतः पुत्रः पठति चेत् भवतः वृद्धावस्था रक्षिता भविष्यति, अन्यथा नष्टा भविष्यति। वृद्धाश्रमे भवन्तं एषः प्रेषयिष्यति। वृद्धावस्था यदि कस्यापि रक्षणीया चेत् संस्कृत विषयः पठनीयः, संस्कृत विषयक संस्काराः ग्रहणीयाः। एतदर्थं संस्कृतं पठनीयं। बहवः तादृशाः विषयाः सन्ति, तेषां सम्यक् अनुसन्धानपूर्वकं यदि समाजस्य पुरतः वयम् उपस्थापनं कुर्मः चेत् समाजस्य दृष्टिः परिवर्तिता भवति। एतत् दायित्वं मित्राणि अस्माकमेव दायित्वम्। अन्यः कोऽपि आगत्य तत् कार्यं न करिष्यति। गणित शिक्षकः आगत्य तत् कार्यं न करिष्यति, विज्ञान शिक्षकः आगत्य तत् कार्यं न करिष्यति। सः गणितस्य वेतनं प्राप्नोति, संस्कृतस्य वेतनं न प्राप्नोति। तस्य दायित्वं नास्ति, दायित्वं मम। कस्य दायित्वं? मम दायित्वं। तथा मया चिन्तनीयम्। इतोपि संस्कृत विषये ये बालाः पठन्ति तेषां पुरतः ममेव उदाहरणं वदामि चेत्, प्रथमवारं षष्ठीकक्षातः अहम् आरब्धवान् संस्कृतं पठितुं। प्रायः सर्वत्र उत्तरभारते तु तथैव अस्ति। षष्ठीकक्षातः अस्ति खलु संस्कृतम्? अस्तु, आङ्ग्लभाषा कस्मात् कक्षातः अस्ति? सर्वकारी विद्यालयेषु न, देहल्यां वयं स्मः सर्वकारी विद्यालयेषु प्रथमकक्षातः। अस्तु, सम्यक्। प्रथमकक्षातः द्वादशमी कक्षापर्यन्तं निरन्तरम् आङ्ग्लभाषां पठन्ति जनाः। तथैव अस्ति खलु? ततोपि अधिकं विश्वविद्यालयस्तरे अपि एकवर्षम् अथवा वर्षद्वयम् अनिवार्यतया पठनीयमेव भवति आङ्ग्लं। त्यजन्तु, तदपि त्यजन्तु। यः MA अङ्ग्रेजी कृतवान् अस्ति तादृशाणां विषये पृच्छन् अस्मि। तादृशाः ये MA अंग्रेजी उत्तीर्णाः सन्ति, तादृशाः कति जनाः सन्ति भारते ये आंग्ल भाषा माध्यमेन संभाषणं कुर्वन्तः भवन्ति। आंग्ल माध्यमेन संभाषण सामर्थ्यं येषु अस्ति। कति प्रतिशत जनाः स्युः? वदन्तु। प्रतिशतं वदामः, 10%। कोऽपि वदति वा 15%?
तथा न्यूनम अस्ति चेत् चिंता नास्ति। अहं चिन्तयामि 15% स्युः। किमर्थं भारते प्रथमकक्षातः MA पर्यन्तम् आङ्ग्लं पठितवान् अस्ति, किन्तु आङ्ग्लमाध्यमेन सम्भाषणं कर्तुं न शक्नोति। कारणं किम्? हा, उत्थाय वदतु भगिनी। व्यवहारे नास्ति। सत्यं वदामि। एतदपेक्षया यदि ब्रिटेन देशे कोऽपि बालः उत्पन्नः प्रथमवारं सः फुस्फुसाना करोति न, तदपि आङ्ग्लमाध्यमेन करोति। अस्माकं भारते MA अंग्रेजी अस्ति, तथापि आङ्ग्लभाषां वक्तुं सामर्थ्यं नास्ति, किन्तु ब्रिटेन देशे प्रथमवारं यदा वदति तदानीं किं वदति? आङ्ग्लशब्दं वदति। कारणं परिवेशस्य। तो अस्माभिः अपि तथैव परिवेश निर्माणं करणीयम्। यदि तथा परिवेशः अस्माकं विद्यालये अस्ति चेत् छात्राः संस्कृतं वदिष्यन्ति। यदि परिवेशः नास्ति चेत् न भवितुं शक्नोति। परिवेशस्य उदाहरणं वदामि। अत्र रमेश जी अस्ति, मम सहाध्यायी अस्ति, पृष्ठे उपविष्टः रमेश नायकः। यदा अहं प्राक्शास्त्री प्रथम वर्षे प्रविष्टवान् तदारभ्य आचार्य प्रथम वर्ष व्याकरणस्य छात्रः आसम्। जनवरी मास पर्यन्तं मुखे संस्कृत भाषा न आसीत्। मुखे विषयः आसीत्, किन्तु संस्कृत भाषा मुखे न आसीत्। वाक्यद्वयमपि वक्तुं सामर्थ्यं न आसीत्। ईश्वरेण अवसरः प्रदत्तः। एकं शिबिरं गतवान्। 10 दिनानि घण्टाद्वयम्। जीवनमेव परिवर्तितम्। ततः पूर्वं चिन्तनम् आसीत् व्यवसायं करोमि, IAS परीक्षां लिखामि, आर्मी मध्ये गच्छामि, RTGSU भवामि, यत्किमपि बहु चिन्तनं जायमानम् आसीत्। अनन्तरं जीवनमेव परिवर्तितं जातम्। कारणं तथा परिवेशः तत्र आसीत्। अस्माभिः अपि परिवेश निर्माणं करणीयम्। येषु सामर्थ्यं नास्ति संस्कृतं वक्तुं, चिन्ता नास्ति। इदानीं यावत् नासीद् अग्रे तु भवितुं शक्नोति। अग्रे तु भवितुं शक्नोति न? अग्रे साधयितुं शक्नुमः। यद् गतं तद् गतं। बीती ताहि बिसार्दे रही सो राख। भविष्ये अस्माकं हस्ते सर्वम् अस्ति। जीवनं यदा जागरणम् अस्ति, जब जागो तभी सवेरा है, जब जागो तभी जीवन है। तथा विचिन्त्य अद्यारभ्य एतद् वयं साधयितुं शक्नुमः। किं करणीयम्? इतोपि एकम् उदाहरणं वदामि। भाषाविषयकं जटिलताविषये आदौ एव मया उक्तम् आसीत्। पञ्जाबी भाषां के जानन्ति अत्र? त्रयः चत्वारः। हाँ, सम्यक्। 5 जनाः सन्ति। सम्यक्। अन्ये पञ्जाबी भाषां न जानन्ति। पञ्जाबी माध्यमेन सम्भाषणमपि कर्तुं न शक्नुवन्ति प्रायः। अस्तु, अत्र एकं डीजे अत्र अस्ति खलु। एकवारं ढोल जगीरोदा इति अत्र चालयामः चेत् किं भविष्यति? सर्वे नृत्यं करिष्यन्ति। ततोपि अग्रे न केवलं नृत्यं करिष्यन्ति, अपितु गीतस्य ये शब्दाः सन्ति तेषां साक्षात् उच्चारणमपि करिष्यन्ति। कारणं पञ्जाबी भाषां न जानन्ति, तथापि गीतस्य उच्चारणं कुर्वन्ति, गायनं कुर्वन्ति। कथं भवितुं शक्नोति? भाषायाः स्वरूपं भवति, भाषायाः सोपानानि भवन्ति। श्रवणं। यावद् श्रवणं नास्ति तावद् भाषणं न शक्यते। इदानीं ढोल जगीरोदा, अस्माकं गृहे विवाहाः भवन्ति ढोल जगीरोदा, मुण्डन संस्कारः ढोल जगीरोदा, जन्मदिवसः ढोल जगीरोदा। इतोपि अधिकं वदामि चेत् ये वृद्धाः भवन्ति तेषाम् अन्त्येष्टि समये अपि ढोल जगीरोदा। अहं दृष्टवान् अस्मि। वृद्धानाम् अन्त्येष्टि समये उत्सव सदृशं किमपि आचरणं भवति अस्माकं समाजे। तस्य मोक्ष प्राप्तिः अभवत्, तथा आचरणं क्रियते। तत्र ढोल एतद् डीजे इत्यादिकम् इदानीं सर्वत्र प्रायः भवति। तत्रापि श्रुतवान् अस्मि। एतदर्थं वयं सर्वे स्मृतवन्तः। ढोल जगीरोदा इति पञ्जाबी गीतं। भाषां न जानीमः, गीतं वयं स्मृतवन्तः। तद्वदेव बालः विषयं न जानाति, चिन्ता नास्ति, किन्तु यदि वयं श्रावयामः
चेत अवश्यं सः संस्कृत संभाषणं कर्तुं सिद्धः भविष्यति। एतद् अस्माकं दायित्वं प्रथमं सोपानमस्ति श्रवणं। श्रवणस्य अवसराः अस्माभिः प्रदेयाः। यदि अस्माकं सामर्थ्यम् अस्ति उत्तमं, सामर्थ्यं नास्ति सामर्थ्यवर्धनं कुर्मः। संस्कृत संभाषण दृष्ट्या सामर्थ्यवर्धनाय बहवः वर्गाः भवन्ति। तत्र गत्वा वयं सामर्थ्यवर्धनं कुर्मः, तदनन्तरं संस्कृतं वदामः, कक्षायां संस्कृत वातावरणं कुर्मः। ततोपि अधिकं यदि तदापि न्यूनता अस्ति चेत् मध्ये मध्ये 5 दिनेषु 7 दिनेषु तादृशान् अमोलमणि सदृशान्, नारायण स्वेदी सदृशान्, दीप्ति भगिनी सदृशान् आह्वयामः विद्यालयं। भवान् मम विद्यालयम् आगच्छतु, अर्धघण्टापर्यन्तं किमपि विषयम् उपस्थापयतु, छात्रेभ्यः अवसरः भवति संस्कृतं श्रोतुं। तथा तु कर्तुं शक्नुमः खलु? तथा अवसराः तु सन्ति एव। तावता मासाभ्यन्तरे वयं स्वयं सिद्धाः भविष्यामः। अनन्तरं वयं संस्कृतं वदामः। वयं संस्कृतं वदामः चेत् अस्माकं छात्राः अपि संस्कृतं वदिष्यन्ति। एकः उपायः। यत्र यत्र संस्कृतं श्रोतुम् अवसराः भवन्ति तस्य अन्वेषणं कृत्वा छात्रान् बोधयामः। संस्कृतवार्ताः